ಹರೇ ಕೃಷ್ಣ ಎ ಬಿ ಸಿ ಡಿ ಅಕ್ಷರಮಾಲೆಯಲ್ಲಿ ಎಫ್ ಕ್ಯೂ ಎಕ್ಸ್ ಝಡ್ ಅಕ್ಷರಗಳನ್ನು ಹೊರತುಪಡಿಸಿ ಉಳಿದೆಲ್ಲ ಅಕ್ಷರಗಳಿಗೆ ಹೊಂದುವಂಥ ಭಗವದ್ಗೀತಾ ಶ್ತೋತಗಳು ಯೆ ಅನನ್ಯಚಿಂತೆಯಂತ ಮಾೇ ಜನಾ ಪರ್ಯುಪಾಸತೆ ತೀಕ್ತಾರಾಂ ಯೋಗಕ್ಷೇಮಂ ಮಹಾಮ್ಯಹಂ ಬಿ भयाद्रणादपरतं मन्स्यन्ते त्वां महारथाः येषाञ्च त्वं बहुमतो भूत्वा यास्य शिलाभवं सि क्लेशोऽधिकतरस्तेषामव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते डि

गतिर्भर्ता प्रभुस्साक्षीनिवासशरणं प्रभव प्रभवप्रलयस्थानं निधानं बीजमव्ययम् हच् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्षसे महीम् युद्धाय कृतनिश्चयः ऐ इन्द्रियाणि परम्याहूरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सः ये चातस्य हि ध्रुवो मृत्युध्रुवं जन्ममृतस्य च तस्मादपरिहारेऽर्तेन त्वं शोचितुमर्हसि के कर्मण्येवाधिकारस्ते फले मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोस्त्वकर्मणि यल्लेलीहसेग्रसमानः समन्ताल्लोकान्समग्रान् वदनैर्जलद्भिः तेजोभिरापूर्य जगत्समग्रम्भास्वस्तु तवोग्रा प्रतपन्ति विष्णो यं मन्मनाभवमद्भक्तामद्याजी मां नमस्कुरु मामेवैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे नियतं कुरु कर्मत्वं कर्म कर्मणः शरीरयात्रापि च तेन न प्रसिद्धेदकर्मणः तत्सदिति निर्देशो ब्रह्मणस्त्रिविदस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्चाविहिता पि परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे यस् सर्वधर्मान् परित्यज्य मामेकशरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि माश्रुचः राजन्संस्कृत्य संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तानि सर्वाणि संयम्य युक्त आसीतमत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठित यु उद्धरेदात्मनात्मानात्मानामवसादयेत् आत्मै बन्धुरात्मैव रिपुरात्मनः वि विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनिचैव स्वपाके च पण्डितः समदर्शिनः डब्ल्यु वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात्तक्तैव परिदह्यते वै यत्र योगेश्वरकृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम